सर्वेभ्यो 20तमः मंगलवारं पाठस्य आरम्भः। शुक्ला विष्णुं शशिवर्णं प्रसन्नयेत् सर्वविघ्ने सरस्भ्यं वरदे कां विद्यारम्भं सिद्धिर्भवतु। मन्नाथः मद्गुरुश्री ममात्मा तस्मै श्री ओ शान्तिः। अस्तु, अद्य आरभ्य विषयग्रन्थस्य पठनम्। अद्य किं किं पठितं संक्षेपेण स्मरामि। आदौ प्रथमः पाठः विभक्तिवल्लरी इत्यस्मिन् ग्रन्थे क्लेशं तत्र नामपि सम्यक् सर्वैः यदि वयं क्षम्यतां महोदय, सम्यक् न शृणोमि। अन्येषामपि मम ध्वनिः सम्यक्? अहमपि सम्यक् न शृणोमि महोदय, किञ्चित् मध्ये मध्ये भग्नः भवति। एवं वा? किं करोमि इत्युक्ते अस्य परिवर्तनं करोमि। जालस्य तदर्थम् एकं हरिः ओम्। अधुना कथम् अस्ति? सम्यक् श्रूयते वा? शृणोमि महोदय। आं महोदय। जालसम्पर्कस्य परिवर्तनं तु अहं कृतवान्। इदानीं सम्यक् अस्ति वा? एकवारं पुनः श्रुत्वा वदन्तु। सम्यक् श्रूयते महोदय, सम्यक् शृणोमि महोदय। अस्तु, तर्हि पुनरेकवारं वदामि। एतावत् पर्यन्तम् अस्माभिः किं किं पठितं चेत् तत्र परिचयग्रन्थे प्रथमः पाठः समापितः। तदनन्तरं विभक्तिवल्लरी इत्यस्मिन् ग्रन्थे सप्तविभक्तीनामपि अभ्यासः सम्यक् कृतः। तत्र प्रायः सर्वैः अपि 50 अधिकानि वाक्यानि पठितानि, 300 वाक्यानि लिखितानि अपि इति अहं मन्ये। तत्र कदा द्वितीया विभक्तिः, कस्मिन् अर्थे का विभक्तिः लेखनीया इत्यत्र भवताम् अभ्यासः तु सम्यक् अभवत्। तस्य समन्वयः, तस्य अप्लिकेशन् इतः परं कर्तव्यं भवति। यदा वयं पुनः परिचयग्रन्थे प्रवेशं कुर्मः अद्य आरभ्य, तत्र यदा यदा वाक्यानि आगच्छन्ति तत्र सावधानतया पठन्तु, सावधानतया पश्यन्तु। वाक्ये कानि पदानि सन्ति,
क्रियापदं किं, नामपदं किं, प्रतिपदं तत्र का विभक्तिः, किमर्थम् एषा एव विभक्तिः अत्र प्रयुक्ता इति सावधानतया यदि वयं शृण्मः, पठामः, पश्यामः तदा एतत् ज्ञानम् अस्माकं सहजं भविष्यति। सहजं नाम अविचिन्त्य अपि तस्य प्रयोगः अस्माकं मुखात् सरलतया निस्सरति इति वक्तुकामः अस्मि। अधुना प्रवेशं कुर्मः परिचयग्रन्थे। तर्हि सर्वेषां हस्ते परिचयग्रन्थः अस्ति इति अहं भावयामि। तत्र प्रथमपाठे एव पठितानां श्लोकानां पुनरुच्चारणम् एकवारं कुर्मः। अहम् आदौ उच्चारणं करोमि, तदनुसृत्य यस्य नाम अहं वदामि सः जनः तस्य पुनरुच्चारणं करोतु। आदौ रूपालक्ष्मी भगिनी, तत्र प्रथमपाठे प्रथमा सूक्तिः कार्याणां कर्मणा पारं यो गच्छति स बुद्धिमान्। पुनः वदतु रूपालक्ष्मी भगिनी। पृष्ठसङ्ख्या प्रथमपाठः परिचयग्रन्थे प्रथमः पाठः। ओके, संख्या 1 इत्येव अस्ति। कार्याणां नमस्ते महोदय। कार्याणां कर्मणा पारं यो गच्छति स बुद्धिमान्। सम्यक्। इदानीम् अग्रे पुटसंख्या भवति 8। भवती एव वदतु। तत्र पुटसंख्या अस्ति 8। तत्र यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेषस्य। तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि। तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि। सम्यक्। अधुना प्रतिभा भगिनी, पुटसंख्या अस्ति 11, चाटुश्लोकः। यस्य षष्ठी चतुर्थी च विहस्य च विहाय च। यस्य षष्ठी चतुर्थी च विहस्य च विहाय च। यस्याहं च द्वितीया स्यात् द्वितीयास्यामहं कथम्। यस्याहं च द्वितीया स्यात् द्वितीयास्यामहं कथम्। अग्रे 12, पुटसंख्या 12। तत्र 2 सुभाषिते स्तः। प्रतिभा भगिनी एव। आशायाये दासास्ते दासाः सर्वलोकस्य। आशायाये दासास्ते दासाः सर्वलोकस्य। आशा येषां दासी तेषां दासायते लोकः। आशा येषां दासी तेषां दासायते लोकः। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः। तीर्थं फलति कालेन सद्यः साधु समागमः। तीर्थं फलति कालेन सद्यः साधु समागमः। अधुना राधिका भगिनी, पुटसंख्या अस्ति 19, 90। तत्र अन्वयक्रमः इत्यस्मिन् भागे कूजन्तं राम रामेति मधुरं मधुराक्षरम्। कूजन्तं राम रामेति मधुरं मधुराक्षरम्। आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्।
आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् इक्ष्वाकुवंश प्रभवो रामो नाम जनैः श्रुतः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी नियतात्मा महावीर्यो धृतिमान् वशी। सम्यक्। इदानीं राधिका भगिनी भवती एव पुटसङ्ख्या अस्ति 22। यत्त्वगस्थिगतं पापं देहे तिष्ठति मामके यत्त्वगस्थिगतं पापं देहे तिष्ठति मामके प्राशनं पञ्चगव्यस्य दहत्यग्निरिवेन्धनम् प्राशनं पञ्चगव्यस्य दहत्यग्निरिवेन्धनम्। उत्तमम्। इदानीं द्वितीयं पाठं पश्यतु। तत्र प्रथमा सूक्तिः या वर्तते, राधिका भगिनी भवती एव अनुवदतु। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। प्रायः एषा सूक्तिः अपि कस्यचित् सुभाषितस्य एव प्रथमा पङ्क्तिः। आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः। आलस्यं नाम लेजिनेस् इति, किन्तु तेलुगु भाषायाम् आलस्यम् इति पदस्य कः अर्थः ज्ञायते वा? कन्नड भाषायां कः अर्थः आलस्यम् इति पदस्य? सोमारितन। तेलुगु भाषायाम् आलस्यं नाम टू डिले। ఆలస్యం చెయ్యొద్దు, తొందరగా వచ్చేసాయి, డోంట్ డిలే, కమ్ క్విక్లీ। किन्तु अत्र सः अर्थः न स्वीकर्तव्यः। यथा कन्नड भाषायां सोमारितन इति अर्थः अस्ति, सः एव अर्थः अत्रापि अस्माभिः अवगन्तव्यः। आलस्यं हि किन्तु कस्मिंश्चित् प्रसंगे एव, सर्वत्र न संगच्छते। To delay is not always to mean to be lazy. आलस्यं हि इति अव्ययम् अस्ति। मनुष्याणां, मनुष्य शब्दः का विभक्तिः, किं वचनं? षष्ठी विभक्तिः बहुवचनं। षष्ठी विभक्तिः बहुवचनं। मनुष्याणां महान् रिपुः, रिपुः नाम शत्रुः। रिपुः इत्यस्य अर्थः शत्रुः। सामान्यः शत्रुः नास्ति आलस्यं, महान् रिपुः, महान् शत्रुः अस्ति। पुनश्च एषः शत्रुः कुत्र निवसति? इदानीं भारतस्य शत्रुः अस्ति पाकिस्तानं, किन्तु एषः शत्रुः कुत्र अस्ति? अस्माकं देशे नास्ति, अस्माकं प्रतिवेशी अस्ति। एवं शत्रुः राज्ये एव न भवति, गृहे एव न भवति। शत्रुः सर्वत्र सर्वदा अपरत्र भवति, अपरस्मिन् देशे अथवा प्रतिवेशी देशे एवं शत्रुः भवति। किन्तु आलस्यं सामान्यः रिपुः नास्ति, महान् रिपुः अस्ति। किमर्थम् इत्युक्ते एतद् आलस्यं कुत्र निवसति? अस्माकं शरीरे एव निवसति, अस्माकं देहे, अस्माकं मनसि, अस्माकम् अन्तः एव निवसति। तादृशः महान् रिपुः, तादृशः महान् शत्रुः एतद् आलस्यम्। अतः तत्र किं पदं लिखितं? शरीरस्थः, शरीरे तिष्ठति इति शरीरस्थः। स्तः इति तत्र एकं शब्दं पश्यन्तु, स्तः इति। शरीरस्थः इत्यस्य अर्थः अस्ति
शरीरे तिष्ठति इति शरीरस्थः। आलस्यं हि मनुष्याणां शरीरे तिष्ठति। शरीरे तिष्ठति इति पदद्वयम्। इदानीं पदद्वयस्य स्थाने एकमेव पदं शरीरस्थः। शरीरस्थः नाम शरीरे तिष्ठति। तर्हि एषः महान् शत्रुः कुत्र तिष्ठति? एषः महाशत्रुः मनुष्याणां शरीरे एव तिष्ठति। यदि शरीरे एव तिष्ठति तस्य नाशः सुलभः नास्ति। तस्य ग्रहणं टु कैच इट। इदानीं चोरः ग्रहीतव्यः चेत् आदौ चोरस्य स्थानं ज्ञातव्यम्। सः चोरः तत्र भित्तिः अस्ति, भित्तेः पृष्ठतः निगूढः अस्ति। निगूढः नाम हैडिंग, प्रच्छन्नः अस्ति, हैडिंग। आदौ चोरस्य स्थानं ज्ञातव्यं, तदनन्तरं चोरस्य ग्रहणस्य उपायः चिन्तनीयः। तर्हि अहं कुतः आगत्य चोरस्य ग्रहणं करोमि इत्येव आरक्षकाः चिन्तयन्ति। तद्वदेव मनुष्याः अपि चिन्तनं कुर्युः। मम शत्रुः कुत्र अस्ति? अस्माकं शत्रवः सर्वे शरीरस्य अन्तः मनसि तिष्ठन्ति। अरिषड्वर्गः कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यम् इति एते षड् शत्रवः। षड् शत्रवः। एते षड् शत्रवः अस्मात् बहिः न तिष्ठन्ति, अस्माकम् अन्तः तिष्ठन्ति। तदनन्तरं तेषाम् अस्तित्वम् अस्माभिः ज्ञातव्यं। तदनन्तरं तेषां ग्रहणं पुनश्च तेषां निस्सरणम्, अपगमनम्, अपसरणम्। अस्माकं शरीरात् ते शत्रवः निस्सारणीयाः। अस्माकं मनसः ते शत्रवः निस्सारणीयाः, अपसारणीयाः। तदा एव मनुष्यः सिद्धः भवति। आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः। इदानीम् अत्र पदेषु संशयः अस्ति वा? विभक्तिविषयं वा अन्यत् तत्र यत्किमपि विषयम् अधिकृत्य संशयः अस्ति वा? स्पष्टं वा? नमस्कारः महोदय। प्रथम सूक्तिः अस्ति खलु, तत्र संशयः अस्ति वा? कार्याणां कर्मणा पारं यो गच्छत बुद्धिमान्। पृच्छतु, तत्र कः प्रश्नः भगिनी? कर्मणा पारं यो गच्छति। तत्र अत्र अन्वयः एवं कर्तव्यः। अन्वयः नाम पदानां क्रमः। अत्र श्लोकस्य कश्चन भागः अस्ति। श्लोके किं भवति? पदानि इतस्ततः भवन्ति, क्रमेण न तिष्ठन्ति। श्लोके पदानि यथावत् क्रमेण न तिष्ठन्ति, इतस्ततः भवन्ति। तर्हि आदौ अत्र अस्य वाक्यांशस्य अन्वयः कर्तव्यः। यः कर्मणा नाम कर्मद्वारा, कर्ममाध्यमेन यः कर्मणा कार्याणां पारं गच्छति सः बुद्धिमान् भवति। यः कार्यं कृत्वा कर्मणा, तृतीया विभक्तिः। अत्र साधनं, कर्तर्या वस्त्रं कर्तयामि, कर्तर्या वस्त्रं कर्तयामि। साधनार्थे कर्मणा, कर्मं कृत्वा, कर्मद्वारा, कर्ममाध्यमेन, परिश्रमेण यः कार्याणां सिद्धिं प्राप्नोति, कार्याणां पारं गच्छति, सः बुद्धिमान् इति अर्थः। ಸಾಧು. ಅಂದ್ರೆ ಅದು ಇನ್ನೊಂದು ಭಾವ, ಅದು
ಅಂದ್ರೆ ಅವಕಾಶಕ್ಕೆ ಕಾಯೋದು ಬೇಡ ಅಂತನ್ನೋ ಅರ್ಥಕ್ಕ ಸರ್ ಅದು ಆ ತರನ ಪ್ರಯತ್ನದಿಂದ ಸಾಧಿಸಬೇಕು ಆ ತರನ इत्युक्ते यदा वयं किमपि कार्यं स्वीकुर्मः तदा अवश्यं विघ्नाः भवन्ति अतः यदा विघ्नाः आयान्ति तदा केचन जनाः परिभूताः भवन्ति परिभूताः डिफीटेड भवन्ति अहं इतः अग्रे गन्तुं न शक्नोमि मम धैर्यं नास्ति मम शक्तिः नास्ति अहम् एतत् कार्यं त्यजामि इति जनाः कार्यं त्यजन्ति किन्तु केचन बुद्धिम् उपयुज्य कष्टानि सम्मुखीकृत्य यत्किमपि भवतु अहं तु कार्यं न त्यजामि इति दृढसङ्कल्पं कृत्वा ये कार्यस्य सिद्धिं प्राप्नुवन्ति कार्यस्य फलं साधयन्ति ते एव बुद्धिमन्तः यतोहि अन्ये भीताः भवन्ति मास्तु मास्तु यदि अहम् एतत् कार्यं करोमि चेत् तर्हि मम महती हानिः भविष्यति लॉस हानिः नाम लॉस महती हानिः भविष्यति किमर्थम् अहं सुखेन जीवामि किमर्थं कार्यं कर्तव्यं तदनन्तरं किमर्थं क्लेशाः पुनश्च क्लेशेभ्यः दुःखं तत्सर्वं किमर्थं तर्हि सः मूढः जनः सः बुद्धिमान् न भवति इति अत्र तात्पर्यम् इदानीं हनुमान् सः तु समुद्रस्य उल्लङ्घनं कृतवान् यदा सः समुद्रस्य उल्लङ्घनं करोति स्म तदा तस्य विघ्नाः आगताः किल कदाचित् कश्चन पर्वतः मध्ये विघ्नरूपेण आगतः काचित् सिंहिकी इति काचित् राक्षसी अपि आगता पुनः यदा सः लङ्कादेशं प्रवेशं करोति स्म तत्र अपरा राक्षसी लङ्किनी अपि आगता बहवः विघ्नाः पुनः तत्र सर्वत्र सः अन्वेषणं करोति तथापि सीतायाः अस्तित्वं सः न ज्ञास्य सः न प्राप्नोति कुत्र अस्ति एषा महती सीता इदानीं पश्यन्तु मित्राणि किं हनुमान् पूर्वं सीतां दृष्टवान् वा न एव न किं पूर्वं हनुमान् लङ्का प्रदेशं गतवान् वा नैव नूतनं यः जनः अन्वेषणीयः या सीता लक्षणीया सा अपि हनुमता पूर्वं न दृष्टा लङ्कादेशः पूर्वं न गतः देशान्तरं हनुमतः कृते दण्डकारण्यं वा तत् स्थानं सर्वं सुपरिचितं सः नेत्रं पिधाय अपि सः सर्वत्र अटित्वा सः वृक्षः तत्र अस्ति एषः वृक्षः अत्र अस्ति इति वक्तुं सः समर्थः किन्तु सः देशान्तरं गच्छति अपरं देशं गच्छति तत्र पर्वताः नूतनाः वृक्षाः नूतनाः जनाः नूतनाः पुनश्च सीतायाः मुखपरिचयः अपि नास्ति का सीता अस्तु यदि रामः रूपवान् अस्ति ब्यूटिफुल हैंडसम अस्ति तर्हि सीता अपि रूपवती इति केवलं हनुमान् पूर्वं श्रुतवान् तर्हि का सीता तत्र रावणस्य प्रसिद्धिः का सः तु अन्विष्य इत्युक्ते अन्वेषणं कृत्वा याः रूपवत्यः स्त्रियः सन्ति लोके all the beautiful women सः रावणः ताः सर्वाः अपि संगृह्य बलात्कारेण संगृह्य तत्र लंका भवने सः ताः रक्षितवान् he has forcefully collected all the beautiful women in the world so रूपवती सीता का तत्र राक्षसान् विहाय राक्षसीः विहाय सर्वाः अपि स्त्रियः सुन्दर्यः एव तर्हि सीता का महान् क्लेशः हनुमतः मध्ये यदि भवन्तः सुन्दरकाण्डं पठन्ति बहुवारं हनुमान् चिन्तयति
अहम् असफलीभूतः अभवम्, अहम् आत्मदेहत्यागं करोमि, सूसैड् करोमि इत्यपि सः चिन्तयति। अहं समुद्रं गत्वा तत्र पतामि, प्राणत्यागं करोमि, किन्तु पुनः तस्य बुद्धिः उद्भवति, यदि अहं तथा करोमि चेत् तर्हि का कीर्तिः, अपकीर्तिः एव भवति। तर्हि सुग्रीवस्य यत् वाक्दानं, सुग्रीवः किं करोति, वाक्दानं करोति, प्रामिस्, वाक्दानं करोति, रामाय वाग्दानं करोति, अहं सीतायाः अन्वेषणम् अवश्यं करोमि इति वाग्दानं कृतवान्। तर्हि स्व ईश्वरस्य, स्वराज्ञः इत्युक्ते सुग्रीवस्य वचो भङ्गः भवति, ब्रेकिंग ऑफ प्रॉमिस, वचो भङ्गः भवति इत्यादिकं सर्वं पुनः पुनः आत्मानं स्मारयित्वा स्वतः एव धैर्यं सम्पाद्य पुनः उत्साहवान् भूत्वा पुनः अन्वेषणे हनुमान् मतिं करोति। अतः तत्र बुद्धिः आवश्यकी। बुद्धिः भवति आत्मनः, अंतरात्मनः वाक्। सम्यक् शृण्वन्तु, बुद्धिः का? बुद्धिः अस्ति अंतरात्मनः वाक्। मनः किं? मनः तु बहिः विद्यमानैः पदार्थैः प्रभावितं वस्तु मनः, किन्तु बुद्धिः अन्तः शुद्धरूपेण तिष्ठति। अस्माकं जीवात्मनः वा परमात्मनः वा वाक् एव बुद्धिः। अतः बुद्धिमान् धैर्यम् अवलम्ब्य कार्यस्य सिद्धिं करोति, कर्म कार्याणां पारं गच्छति। He will go beyond the boundary of the task to be achieved, which means he achieved the task इति तात्पर्यं तत्र। अस्तु, अधिकमेव उक्तवान्, क्षम्यताम्। No sir, it was better. अतः हनुमता यत् कार्यं साधितं सर्वैः चिन्तनीयं। हनुमान् वृक्षाणाम् उपरि कूर्दनं करोति, he jumps over trees. Does he have experience jumping over waters? No. Going to Lanka? No. Searching for a person whom he has not seen at all before, no photo reference also, only some descriptions, no GPS, no photo reference, nothing, no missing wanted posters, nothing, absolutely new terrain, and he has to go as a spy. He should not get caught before he achieves his goal. If he gets caught before he achieves his goal, the mission is a failure. So many constraints, yet he achieves. Therefore, that Kandam of Ramayanam is called Sundara Kandam. Sundara Kandam. That we hadn't heard, sir, about that. What Hanuman experienced about the failure and. अस्ति तत्र सः प्रसङ्गः अपि अस्ति वाल्मीकि रामायणे। कदाचित् अग्रे तस्य प्रसङ्गस्य पठनं वयं करिष्यामः। बहु सुन्दरम् अस्ति। Everything about how to self motivate. If all the options in front of you are closed, how do you instill confidence within yourself through self talk? Perfect example is how Valmiki describes the state of mind of Hanuman when he's going through the efforts and he's still not able to find Sita. How the mind plays tricks on him. The mind tells him, give up, escape, this is not for you. The buddhi tells him, no, wait, you can achieve. The dilemma between manasaha vachanani and buddhehe vachanani tatra Ramayane Maharshina Valmikina samyak nirupitam asti. Tad avashyam sarvaihi pataniyam. Astu, agre gachamah. Praveshagranhe Subhashitah and the first of Parichaya, both are like very good Subhashita. Satyam. तत्रापि विघ्नभयेन केचन कार्यं त्यजन्ति इत्यादिकमपि अस्ति। आरब्धम् उत्तमजनाः न परित्यजन्ति, तदेव भिन्नरूपेण अत्र उक्तं वर्तते। किमर्थम् इत्युक्ते संस्कृतस्य पठनमपि अस्माकं महत् कार्यमेव। मेरुपर्वतस्य आरोहणम् इव, मेरुपर्वतस्य आरोहणम् इव। अतः ज्येष्ठाः
सूक्ति द्वारा अस्मान् प्रेरयन्ति कार्यं मा त्यजन्तु आरब्धम् उत्तमजनाः न परित्यजन्ति सः एव बुद्धिमान् यः कार्याणां पारं गच्छति एवम् अस्मान् चोदयन्ति ज्येष्ठाः उत्तमम् read the following sentence iti yadasti page number 25 read the following sentences mama granthe 25 asti परिचय पाठस्य परिचय ग्रन्थे द्वितीयः पाठः तत्र सबहेडिंग 2 तत्र एकः बालकः क्रीडति रूपलक्ष्मी भगिनी भवती वाक्यानि उच्चैः पठतु पुनश्च अवधानं यत्र भवति इत्युक्ते यत्र संख्यावाचकानि पदानि सन्ति the words that refer to numbers there let your attention be there तत्र एकः बालकः क्रीडति shall I go सर्वाणि वाक्यानि एकः बालकः क्रीडति should I translate sir मास्तु यत्र संशयः अस्ति चेत् भवती पृच्छतु अथवा अन्ये अपि प्रष्टुम् अर्हन्ति संशयः नास्ति चेत् अनुवादः मास्तु अग्रे गच्छतु बालिका विद्यालयं गच्छति एकं फलं नष्टम् अस्ति पर्याप्तम् इदानीं पर्याप्तम् प्रतिभा भगिनी अत्र त्रीणि वाक्यानि सन्ति एकत्र एकः द्वितीये वाक्ये एका तृतीये वाक्ये एकं किमर्थम् एवं तत्र भेदः दृश्यते जेंडर् सर एकनिमिषं प्रतिभा भगिनी उत्तरं वदेत् विशेष विशेषणयोः सम्बन्धः तदेव लिङ्गं तदेव वचनं सा एव विभक्तिः सा एव विभक्तिः सम्यक् तर्हि बालकः इति विशेष्यं विशेषणं भवति एकः इति अतः even numbers in Sanskritam are called visheshanani. You have to remember this concept. Numbers also in Sanskrit will have lingam. In other languages, numbers don't have gender. Into Samskrita bhashayam, sankhyapadanamapi lingam bhavati. Iti amshah smartavyah. Tadarthameva etani vakyani atra likhitani santi. Uttamam uttaram. रूपलक्ष्मी भगिनी अग्रे पठतु चतुर्थं वाक्यं किम् त्रयः चोराः मार्गे धावन्ति तिस्रः महिलाः विपणिं गतवत्यः सभाभवने त्रीणि चित्राणि सन्ति इदानीं मम प्रश्नः to Rupalakshmi Bhagini, you have to tell me the lingam of Trini. Napumsakalingam. How did you conclude that it is Napumsakalingam? Very good. Chitrani is Napumsakalingam, like Phalani. So obviously the Visheshanam also has to be Napumsakalingam. Excellent. Napumsakalingam. So what is the lingam of Tisraha? Tisraha Pullinga. Why is it Pullingam? Is it because Visar? So Tisraha is a Visheshanam Padam. Visheshanam Padam has to always follow which Padam? Oh, there, Mahilaha. Okay. So what is the lingam of what is the lingam of Mahilaha Padam? Strilinga. Strilingam. Tarhi Tisraha tasya kim lingam asti? Strilingam. Strilingam. Vishesha Visheshana. Don't stop at linga. Lingam. Yes, sir. What is the lingam of Trayaha?
पुल्लिङ्गम् किमर्थं पुल्लिङ्गं? चोरः चोरौ चोराः इट् इस् लैक् दट् इस् आल्सो इन् बहुवचन पुल्लिङ्गः ಬಹುವಚನಂ ಪುಲ್ಲಿಂಗಂ. ಕನ್ನಡ ಪ್ರಭಾವಃ ಮಾಸ್ತು. ಬಹುವಚನದಲ್ಲಿದೆ, ಸ್ತ್ರೀಲಿಂಗದಲ್ಲಿದೆ, ಸ್ತ್ರೀಲಿಂಗಂ. अभ्यास ಮಾಡಿಕೊಳ್ಳಿಕ್ಕೆ ಪ್ರಯತ್ನ. अभ्यासः कर्तव्यः. साधु. इदानीम् अग्रे पठतु वाक्यानि. विद्यालये विद्यालये 4 अध्यापकाः पाठयन्ति. अद्य 4 विद्यार्थिन्यः कक्षायां न आगताः. कक्ष्यां द्वितीया विभक्तिः. कक्ष्यां न आगताः. 4 फलानि वृक्षात् पतितानि. सम्यक्. इदानीं राधिका भगिनी, एकनिमिषं. राधिका भगिनी, 4 चतस्रः 4 एकैकस्यापि पदस्य लिङ्गं वदतु. 4 पुल्लिङ्गं, चतस्रः स्त्रीलिङ्गं, 4 नपुंसकलिङ्गं. किमर्थं? कथं भवति तथा वदति? अध्यापकाः बहुवचनं, पुल्लिङ्गं बहुवचनं, 4 चत्वारः इति पदस्य बहुवचनम्. एकवचनं नाम एकत्वं, द्विवचनं नाम द्वित्वं, बहुवचनं नाम त्रित्वं, तस्मात् अधिकं. चतस्रः, तत्र कथं स्त्रीलिङ्गं? विद्यार्थिन्यः. तत्र मूलं पदं किम्? विद्यार्थिन्यौ, पुनः गौर्यः. विद्यार्थिनी विद्यार्थिन्यौ, विद्यार्थिन्यः. सदृशः शब्दः कः? सिमिलर् शब्दः कः? नदी शब्दवत्. नदी शब्दवत्. विद्यार्थिनी, विद्यार्थिन्यौ, विद्यार्थिन्यः. अतः तत्र चतस्रः. अस्तु, तर्हि अवशिष्टानि 3 वाक्यानि रूपालक्ष्मी भगिनी पठतु. 2 4 फलानि वृक्षात् पतितानि. 2 बालकौ भाषणं कृतवन्तौ. 2 बालिके गीतं गीतवत्यौ. मह्यं 2 पत्रे आगते. सम्यक्. अत्र प्रतिभा भगिनी वदतु. 2 2 2 एकैकस्य पदस्य किं लिङ्गम् इति वदतु. 2 इति पुल्लिङ्गशब्दः, द्वितीया द्विवचनं, प्रथमा विभक्तिः द्विवचनं. सम्यक्. 2 इति शब्दस्य स्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः द्विवचनं. 2 अत्रापि नपुंसकलिङ्गः, प्रथमा विभक्तिः द्विवचनं. नपुंसकलिङ्गः न नपुंसकलिङ्गं. नपुंसकलिङ्गं, प्रथमा विभक्तिः द्विवचनं. सम्यक्. इदानीम् अत्र स्थूलाक्षरैः, बोल्ड् लेटर्स्, स्थूलाक्षरैः अत्र 10 पदानि सन्ति. वाक्यरचनां कुर्वन्तु. अहं निमेषद्वयं ददामि. वाक्यानि चिन्तयन्तु. Each of you should tell at least 3 sentences using any of these 10 bold words. एकः, एका, एकं, त्रयः, तिस्रः, त्रीणि, चत्वारः, चतस्रः, 4, 2 2 2. Please, if you want, quickly write 3 sentences, 3 sentences, any 3 sentences, and then I'll give you 2 minutes, and then you have to read out those 3 sentences. Yeah, your time starts now to think and write 3 sentences.
लिखितानि वा त्रीणि वाक्यानि? कः वदति आदौ? अहं वदामि महोदय। प्रतिभा भगिनी वदतु कृपया। अद्य कक्षायां तिस्रः विद्यार्थिन्यः क्रियापदं किम्? आगतवत्यः। उत्तमम्। अद्य कक्ष्यायां तिस्रः विद्यार्थिन्यः आगतवत्यः। शुद्धं वाक्यं। द्वितीयं वाक्यम्? अस्मिन् सुभाषितायां चतस्रः पङ्क्तयः सन्ति। अस्मिन् सुभाषितम् इति नपुंसकलिङ्गं पदम्, अतः तस्य सप्तमी विभक्तिरूपं किं भवति? फलं फले। सुभाषिते। पुनः तद्वाक्यं वदतु। अस्मिन् सुभाषिते चतस्रः पङ्क्तयः सन्ति। चतस्रः पङ्क्तयः सन्ति। पङ्क्तिशब्दः स्त्रीलिङ्गम्, अतः चतस्रः पङ्क्तयः सन्ति। उत्तमम्। अग्रिमं वाक्यं? द्वौ छात्रौ क्रीडाङ्गणे क्रीडतः। द्वौ छात्रौ। यदि तत्र स्त्री छात्राः सन्ति चेत् वाक्यं किं भवति? द्वे छात्रे। द्वे छात्रे क्रीडाङ्गणे क्रीडतः। द्वौ छात्रौ क्रीडाङ्गणे क्रीडतः अथवा द्वे छात्रे क्रीडाङ्गणे क्रीडतः। उत्तमं। राधिका भगिनी? शालायां पङ्क्तौ एका बालिका उन्नता अस्ति। पङ्क्तौ लैन् अल्लि एका बालिका उन्नता अस्ति, टाल् अस्ति। आपणे एकं फलं मधुरं नास्ति। अस्तु। शुद्धम् अस्ति वाक्यं। तृतीयं वाक्यं वदतु भगिनि। अद्य एकः छात्रः सम्यक् श्लोकः पठितवान्। वाक्ये एकः दोषः अस्ति। पुनरेकवारं वाक्यं दृष्ट्वा पुनः तृतीयं वाक्यं वदतु। अद्य शालायाम् एकः बालकः अग्रे श्लोकं सम्यक् पठितवान्। श्लोकम् इति तत्र कर्मपदम्, अतः द्वितीया विभक्तिः। श्लोकं पठितवान्। उत्तमं। रूपालक्ष्मी भगिनी प्रथमं वाक्यं वदतु। त्रयः वृक्षाः उद्याने। क्रियापदं किं? त्रयः वृक्षाः उद्याने अस्ति। अस्ति। त्रयः वृक्षाः उद्यानम्। उद्यानम् इति तत्र नपुंसकलिङ्गं पदम्। तर्हि सप्तमी विभक्तिरूपं किं भवति? फलं फले। उद्यानम् उद्याने। पुनः वाक्यं वदतु। त्रयः वृक्षाः उद्याने सन्ति। साधु। द्वितीयं वाक्यं? श्वः चतस्रः नार्यः आपणं गमिष्यन्ति। उत्तमं। तृतीयं वाक्यं? गृहे
द्वौ वाहनौ सन्ति अल्ल स्तः वाहनम् इति नपुंसकलिङ्गम् अस्ति। तर्हि वाहनं, वाहने, वाहनानि। ओके इदानीं वाक्यं किं भवति? मम गृहे द्वे वाहने स्तः। अस्ति, स्तः, सन्ति। मम गृहे द्वे वाहने स्तः। उत्तमम्। इदानीम् अग्रे गच्छामः। तदेव अत्र लिखितम् अस्ति, यथा अन्येषां पदानां भवति तथैव संख्यापदानामपि विशेष्यविशेषणभावः भवति। इत्युक्ते विशेष्यपदस्य यद्लिङ्गं, या विभक्तिः, यद्वचनं, तद्लिङ्गं, सा विभक्तिः, तदेव वचनं विशेषणस्य संख्यापदस्यापि भवति। अधुना अग्रे गच्छामः। प्रतिभा भगिनी वाक्यानि पठतु। तत्र observe the adjectives and nouns in the following sentences. कर्मकरः उद्याने एकं वृक्षं कर्तितवान् इति अस्ति किल? पठतु भगिनी। अस्तु महोदय। कर्मकरः उद्याने एकं वृक्षं कर्तितवान्। अत्र द्वितीया विभक्तिः आवश्यकं चेत् तत्र लिखन्तु अथवा स्मरन्तु। एकं वृक्षम् इति तत्र द्वितीया विभक्तिः। व्याधः एकेन बाणेन पक्षिणं मारितवान्। अत्र का विभक्तिः? तृतीया विभक्तिः। उत्तमम्। ग्रामे एकस्मिन् पठामि वा महोदय? पठतु अग्रे पठतु। ग्रामे एकस्मिन् गृहे वेदपाठः प्रचलति। का विभक्तिः? सप्तमी विभक्तिः। कार्यक्रमे लिङ्गमपि भवन्तः पार्श्वे लिङ्गमपि लिखन्तु। शार्ट् फार्म् लिखन्तु। आङ्ग्लभाषया वा संस्कृतभाषया वा पुल्लिङ्गस्य पु, स्त्रीलिङ्गस्य स्त्री, नपुंसकलस्य नपु इति लिखन्तु। एकं वृक्षं किं लिङ्गं? पुल्लिङ्गः। पुल्लिङ्गम्। एकेन बाणेन तत्र किं लिङ्गं? पुल्लिङ्गमेव। बाणः। बाणशब्दः पुल्लिङ्गे भवति। बाणः। उत्तमम्। एकस्मिन् गृहे तत्र किं लिङ्गं? नपुंसकलिङ्गम्। वेरी गुड। अग्रिमं वाक्यं। कार्यक्रमे एकया बालिकया गीतं गीयते। विभक्तिः लिङ्गम्। स्त्रीलिङ्ग तृतीय। उत्तमं। सर्वे लिखन्तु पार्श्वे, स्पष्टं भवति तदा। अग्रिमं वाक्यम्। एकस्यां कपाटिकायां केवलं क्रीडनकानि सन्ति। सप्तमी विभक्ति महोदय। स्त्रीलिङ्ग सप्तमी। कपाटिकायां, लतायां, सीतायाम् इति सप्तमी विभक्तिः स्त्रीलिङ्गशब्दस्य। एकस्यां। तर्हि इदानीं किं कुर्मः इत्युक्ते प्रवेशग्रन्थः अपि पार्श्वे अस्ति वा? अस्ति महोदय। प्रवेशग्रन्थे एकशब्दस्य रूपाणि सन्ति। तानि रूपाणि प्रतिभा भगिनी पठतु एकवारम्। एकशब्दस्य मम आङ्ग्लग्रन्थे 214 इति अस्ति। अकारान्तः नित्यम् एकवचनान्तः एकशब्दः। पुल्लिङ्गे रूपाणि पठतु प्रतिभा भगिनी। अस्तु महोदय। एकः, एकम्, एकेन, एकस्मै, एकस्मात्, एकस्य, एकस्मिन्। उत्तमं। राधिका भगिनी स्त्रीलिङ्गरूपाणि पठतु। एका, एकाम्, एकया, एकस्यै, एकस्याः, एकस्याः, एकस्याम्। उत्तमं। रूपलक्ष्मी भगिनी।
नपुंसकलिङ्गरूपाणि पठतु। आं महोदय। एकम् एकम् एकेन एकस्मै एकस्मात् एकस्य एकस्मिन्। इदानीं प्रतिभा भगिनी पुल्लिङ्ग एकशब्देन एकं वाक्यं, राधिका भगिनी स्त्रीलिङ्ग एकशब्देन, रूपालक्ष्मी भगिनी नपुंसकलिङ्ग एकशब्देन एकैकं वाक्यं। प्रतिभा भगिनी। रघुवंशे दिलीपः नाम एकः राजा आसीत्। उत्तमं। राधिका भगिनी। ಯಾವ ವಿಭಕ್ತಿ ಆಗ್ತದ ಮಹೋದಯ? भवत्याः इच्छा। एकस्यां लतायां एका श्वेता अಲ್ಲ एकं श्वेतं पुष्पम् आसीत्। अस्तु। रूपालक्ष्मी भगिनी। एकेन वाहनेन बेङ्गलूरुनगरं गतवती। अस्तु, उत्तमम्। एकेन वाहनेन इत्युक्ते वाहनस्य परिवर्तनं भवति न कृतवती। यथा जनाः आदौ ऑटो, तदनन्तरं मेट्रो, तदनन्तरं बस्, किन्तु भवती एकेन वाहनेन गतवती। उत्तमम्। इदानीं पुनः परिचयग्रन्थे इदानीं राधिका भगिनी अग्रे पठतु। षष्ठं वाक्यं, प्रधानमन्त्री। प्रधानमन्त्री त्रिभिः जनैः सह वार्तालापं कृतवान्। त्रिभिः जनैः तृतीयविभक्ति बहुवचनं। लिङ्गं किं भगिनि? महोदय लिङ्गं पुल्लिङ्गं। जनः, जनशब्दः पुल्लिङ्गं, जनैः। उत्तमं। किन्तु तत्र पश्यन्तु, त्रिभिः इति अस्ति। पुल्लिङ्गशब्दानां रामैः, कृष्णैः, मार्गैः इत्येव रूपं भवति, किन्तु त्रि इति शब्दस्य पुल्लिङ्गरूपम् अस्ति त्रिभिः। तत्र अवधानं भवतु, रूपस्य ग्रहणं कुर्वन्तु। अग्रे। त्रयाणां पुस्तकानां नामानि ज्ञातवान्। षष्ठी विभक्ति महोदय। षष्ठी विभक्तिः, वचनं, लिङ्गं सर्वं वदतु। नपुंसकलिङ्गं बहुवचनम्। उत्तमम्। अग्रे। नगरे त्रिषु स्थलेषु कोलाहलः प्रवृत्तः। स्थलं पुल्लिङ्गं महोदय। स्थलं पुल्लिङ्गमस्ति। आम्। सप्तमी विभक्ति। सप्तमी विभक्तिः वचनं बहुवचनं पुल्लिङ्गं। नपुंसकलिङ्गं स्थलशब्दः। एकनिमिषं, तत्र कोशं पश्यामि। नपुंसकलिङ्गम् एव स्थलम् इति नपुंसकलिङ्गम् अस्ति। इदानीं प्रवेशग्रन्थं स्वीकरोतु भगिनी। तत्र पुटसङ्ख्या का अस्ति? 214 इत्येव। तत्र 215 पेज् नम्बर्। पुल्लिङ्गरूपाणि पठतु। त्रिशब्दस्य नित्यं बहुवचनान्तः त्रिशब्दः। त्रयः, त्रीन्, त्रिभिः, त्रिभ्यः, त्रिभ्यः, त्रयाणां, त्रिषु। रूपालक्ष्मी भगिनी स्त्रीलिङ्गरूपाणि पठतु। तिस्रः, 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 त्रिभिः, तिसृभ्यः, तिसृभ्यः, तिसृणां, तिसृषु। पुनरेकवारं पठतु भगिनी, सम्यक् न श्रुतं मया। तिस्रः, तिस्रः, तिसृभिः, तिसृभ्यः, तिसृभ्यः, तिसृणां, तिसृषु। इदानीम् अहं वदामि, सम्यक् शृण्वन्तु। तिस्रः, तिस्रः, तिसृभिः, तिसृभिः इति न, तत्र सकारः एकवारमेव आगच्छति। तिसृभिः। पूर्वं किम्? अर्धसकारः तिस्रः, किन्तु
तृतीया विभक्तिः इत्यारभ्य तिसृभिः तिसृभ्यः तिसृभ्यः तिसृणां तिसृषु तत्र तिसृषु इति द्विवारं सकारस्य उच्चारणं न कर्तव्यम्। अतः पुनः पठतु सर्वाणि रूपाणि। तिस्रः तिस्रः तिसृभिः तिसृभ्यः तिसृभ्यः तिसृणां तिसृषु। सारी भेदः अवगतः वा? साधु। प्रतिभा भगिनी। त्रीणि त्रीणि त्रिभिः त्रिभ्यः त्रिभ्यः त्रयाणां त्रिषु। एकवारम् अत्र यानि रूपाणि लिखितानि सन्ति सम्यक् पश्यन्तु। कुत्र कुत्र समानं रूपम् अस्ति। नपुंसकलिङ्गे प्रथमा विभक्तिरूपं द्वितीया विभक्तिरूपं समानम्, एवमेव स्त्रीलिङ्गे अपि। त्रिषु अपि लिङ्गेषु चतुर्थी विभक्तिरूपं पञ्चमी विभक्तिरूपं समानम् अस्ति। एवं तत्र पश्यन्तु। पुनश्च पुल्लिङ्गे तृतीया विभक्तिः इत्यारभ्य नपुंसकलिङ्गे तृतीया विभक्तिः इत्यारभ्य समानानि रूपाणि। उभयत्रापि त्रिभिः त्रिभ्यः त्रिभ्यः त्रयाणां त्रिषु। एवं रूपाणाम् अत्र यानि यानि शब्दरूपाणि सन्ति तस्य ग्रहणं कुर्वन्तु, सम्यक् सूक्ष्मतया पश्यन्तु। इदानीम् एकैकं वाक्यम्। आदौ राधिका भगिनी पुल्लिङ्गरूपम् आश्रित्य एकं वाक्यम्। त्रयः बालकः आपणं गच्छन्ति। पुनः त्रयः बालकः त्रयः बालकः त्रयः बालकाः बहुवचनं महोदय। आपणं गच्छन्ति। पूर्णं वाक्यं। त्रयः बालकाः आपणं गच्छन्ति। कुत्र गच्छन्ति? आपणम्। आपणं गच्छन्ति। इदानीं प्रथमा विभक्तिरूपं मा प्रयोक्तव्यं। प्रथमा विभक्तिरूपं विहाय वाक्यरचनां कुर्वन्तु। राधिका भगिनी तत् सुलभम् अस्ति। प्रथमा विभक्तिरूपं वदतु राधिका भगिनी। त्रयाणां वृक्षाणां बहूनि फलानि सन्ति। इदानीं वाक्यं चिन्तयतु। त्रयाणां वृक्षाणां बहूनि फलानि सन्ति वा? त्रिषु वृक्षेषु बहूनि फलानि सन्ति वा? त्रयाणां वृक्षाणां बहूनि। कुत्र फलानि कुत्र सन्ति? वृक्षः एव फलस्य आधारः भवति। सप्तमी विभक्तिः। त्रिषु वृक्षेषु बहूनि फलानि। त्रिषु वृक्षेषु बहूनि फलानि सन्ति। उत्तमं। रूपालक्ष्मी भगिनी एकं वाक्यम्। तिसृषु सखीषु वस्त्राणि सुन्दर। आगता सर। तिसृणां तत्र षष्ठी विभक्तिः वक्तव्या। तिसृणां सखीनां वस्त्राणि सुन्दराणि सन्ति। ओके सॉरी सॉरी सॉरी। तिसृणां पूर्णं वाक्यं वदतु। तिसृणां वस्त्राणां सुन्दरं। आ तिसृणां वस्त्राणां वा किं वाक्यं? सखीनां किल? वस्त्रं तिसृणां सख्यां सखीनां सखीनां सुन्दरं सन्ति। किं सुन्दरम् अस्ति? किं सुन्दरं सन्ति? वस्त्रं सुन्दरं सन्ति। वस्त्राणि सुन्दरं सन्ति। वस्त्राणि सुन्दरं सन्ति।
वस्त्राणि सुन्दराणि सन्ति विशेष्य विशेषणभावः समाना विभक्तिः समानं लिङ्गं समानं वचनं भवति विस्मरति पुनः शुद्धं वाक्यं वदतु तिसृणां सखीनां वस्त्राणि सुन्दराणि सन्ति पूर्वं कः दोषः कृतः इति तत्र स्पष्टः वा विषयः बहवः दोषाः तद् भवन्तु दोषाः भवन्ति चेत् चिन्ता नास्ति किन्तु कुत्र किमर्थं दोषः भवति इत्यत्र ज्ञानं स्पष्टं भवति विभक्तिरूपं वस्त्राणि सुन्दरं न भवति वस्त्राणि सुन्दराणि वस्त्रं सुन्दरं वस्त्राणि सुन्दराणि वस्त्रे सुन्दरे इदानीं नपुंसकलिङ्गम् उपयुज्य एकं वाक्यं प्रतिभा भगिनी त्रयाणां ग्रामाणां जनाः मिलित्वा रथोत्सवे भागं वहन्ति त्रयाणां ग्रामाणां जनाः मिलित्वा अथवा सम्मिल्य ल्यप्रत्ययः सम्मिल्य त्रयाणां ग्रामाणां जनाः मिलित्वा अथवा सम्मिल्य रथोत्सवे भागं वहन्ति अथवा गृह्णन्ति गृह्णाति गृह्णीतः गृह्णन्ति गृह्णन्ति वहन्ति अपि साधुप्रयोगः गृह्णन्ति अपि साधुप्रयोगः उत्तमं वाक्यम् अस्तु इदानीं पुनः तत्र परिचयग्रन्थः तत्र रूपालक्ष्मी भगिनी वाक्यं नवमं वाक्यं तदारभ्य पठतु कण्डोले चत्वारि फलानि उत्तमानि सन्ति लिङ्गं वचनं विभक्तिः नपुंसकलिङ्गं बहुवचने एक प्रथमा विभक्तिः बहुवचनं मम अन्तिमः वर्णः अपि अहं श्रोतुम् इच्छामि अन्तिमः वर्णः अपि सम्यक् मकारः सम्यक् मया श्रोतव्यः अग्रिमं वाक्यं चतुरः बालक माता आहूतवती नाम आह्वानं कृतवती कर्द्लु ಅಂತ ಅರ್ಥ she called पुल्लिङ्गं विभक्तिः बहुवचनम् उत्तमं चतुरः is the द्वितीया विभक्ति रूपम of chatur shabdah but chaturah is also another word which means what brilliant chaturah asti clever brilliant smart chaturah so same word chaturah there is prathama vibhakti ekavachanam if it is used as a number here it is dvitiya vibhakti bahuvachanam so you have to see the context and interpret the sentence very good next sentence Upalakshmi Bhagini कार्यक्रमे चतस्रः भगिन्यः सम्यक् कार्यं कृतवत्यः here द्वितीया स्त्रीलिङ्गं द्वितीया विभक्तिः ಬಹುವಚನಂ ಇವಾಗ ಇದು ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಅಂದ್ರೆ ಈ ವಾಕ್ಯದಲ್ಲಿ ಪ್ರಥಮ ವಿಭಕ್ತಿ ಕರ್ತ ಯಾರಿದ್ದಾರೆ ಭಗಿನ್ಯಃ ಸೊ ಡಿಸೈಡ್ ಮಾಡಿ ಪ್ರಥಮ ವಿಭಕ್ತಿನ ದ್ವಿತೀಯ ವಿಭಕ್ತಿನ ಮತ್ತೆ 1 2 ಚತುಸ್ರ ಕಾರ್ಯಕ್ರಮೆ ನದಿ ಶಬ್ದವನ್ನು ಹೇಳಿ ನದಿ ನದ್ಯೌ ನದ್ಯಃ ಭಗಿನಿ ಶಬ್ದವನ್ನು ಹೇಳಿ ಭಗಿನಿ ಭಗಿನ್ಯಃ
भगिनी भगिन्यौ भगिन्यः ಮತ್ತೆ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಅಂತ ಹೇಳ್ತೀರಾ भगिन्यः सरि प्रथमा विभक्ति प्रथमाविभक्तिः बहुवचने अग्रे अग्रिमं वाक्यं वने चतुस्रभिः धेनुभिः सह वत्सः चरति वत्सः ಅಂದ್ರೆ calf young one of a cow वत्सः तृतीयलिङ्गं ಸರಿಯಾಗಿ ಹೇಳಿ तृतीया विभक्ति स्त्रीलिङ्गं तृतीया विभक्तिः बहुवचनं ವೆರಿ ಗುಡ್ ಈಗ ಪ್ರವೇಶ ಗ್ರಂಥನ ಓಪನ್ ಮಾಡಿ ಅಲ್ಲಿ ಚತುರ್ ಶಬ್ದ ಅಂತ ಇರುತ್ತೆ ರೇಫಾಂತಹ ರೇಪಃ ಅಂದ್ರೆ ರಕಾರಃ ರಕಾರಕ್ಕೆ ಇನ್ನೊಂದು ಹೆಸರು ರೇಫಃ ರೇಫಾಂತಹ ನಿತ್ಯಂ ಬಹುವಚನಾಂತಹ ಶಬ್ದಃ ಚತುರ್ ಶಬ್ದಃ ಪುಲ್ಲಿಂಗ ರೂಪಾಣಿ ಪಠತು ರೂಪಾಲಕ್ಷ್ಮಿ ಭಗಿನಿ चत्वारः चतुरः चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णां चतुर्ष वाक्यं चिन्तयतु प्रतिभा भगिनी स्त्रीलिंग रूपाणि चतस्रः चतस्रः चतस्रुभिः चतस्रुभ्यः चतस्रुभ्यः चतस्रुणां चतस्रुषु उत्तमं वाक्यं चिन्तयतु स्त्रीलिंग रूपम् उपयुज्य राधिका भगिनी नपुंसक रूपाणि चत्वारि चत्वारि चतुर्भिः चतुर्भ्यः चतुर्णां चतुर्षु उत्तमम् इदानीं वाक्यानि वदतु रूपालक्ष्मी भगिनी एकं वाक्यं पुल्लिंग रूपम् उपयुज्य चतुर्षु स्यूतेषु फलानि सन्ति उत्तमं वाक्यं प्रतिभा भगिनी चतस्रुषु विद्यार्थिनीषु उत्तमगुणाः सन्ति उत्तमगुणाः सन्ति उत्तमं वाक्यं नपुंसकलिङ्गरूपं राधिका भगिनी चतुर्णां काव्यपुस्तकानाम् एकम् उत्तमं श्लोकम् आसीत् श्लोकः पुस्तके भवति पुस्तकस्य न भवति राधिका भगिनी अवगतं वा श्लोकः पुस्तके भवति सप्तमी विभक्ति पुस्तकस्य न भवति पुनरेकवारं वाक्यं चतुर्णां पुस्तकानाम् आवश्यकता अस्ति कः अर्थः वाक्यस्य चतुर्णां पुस्तकानाम् आवश्यकता अस्ति नाल्कु पुस्तकಗಳ आवश्यकते ಇದೆ ಅಂತ भवती अपरम् एकं वाक्यं वदतु तृतीया विभक्ति रूपम् उपयुज्य चतुर्भिः एकं वाक्यं वदतु मित्रैः सह अहं मन्दिरं गमिष्यामि उत्तमं चतुर्भिः पुत्रैः सह अहं मन्दिरं गमिष्यामि अत्र एषः विचारः एषः विषयः भवद्भिः अवगन्तव्यः तदर्थमेव किञ्चित् किञ्चित् अभ्यासं कारयामि अस्तु इदानीं तत्र महोदय चतुर्थी विभक्ति प्रयोगे एकं वाक्यं वदतु भवती एव वदतु अहं वदेयं वा sorry I have doubts sir so I'm asking you
So you want me to make aham ekam vakyam vadeyam va? Yes, sir. Fourth vibhakti. धनिकः चतुर्भ्यः भिक्षुकेभ्यः अन्नं ददाति. भगवान् चतुर्भ्यः भक्तेभ्यः वरं ददाति. मातुः चतुर्भ्यः धनेभ्यः चतुर्भ्यः बालकेभ्यः पाठः रोचते. चतुर्भ्यः बालकेभ्यः पाठः रोचते. Okay. If we want to make like this, mother served 4 dosas, like few dosas to the children. माता चतुर्भ्यः शिशुभ्यः इदानीं दोसा इति स्त्रीलिङ्गं पदम् इति चिन्तयामः. चतुर्भ्यः शिशुभ्यः दोसाः परिवेशयति. परिवेषणम् ಅಂದ್ರೆ सर्विंग परिवेशयति. दोसाः लताः द्वितीया विभक्तिः बहुवचनं. दोसाः परिवेशयति. का परिवेशयति? माता. केभ्यः परिवेशयति? शिशुभ्यः. Sir, if it is roti, शिशुभ्यः चतुर्भ्यः शिशुभ्यः. आम्. If it is roti, rotyam. रोटिका इति पदमस्ति. तत्पदमपि स्त्रीलिङ्गं पदमस्ति. रोटिकाः. माता रोटिकाः. तर्हि माता कति चतस्रः माता चतस्रः रोटिकाः चतुर्भ्यः शिशुभ्यः परिवेशयति. एका माता चतस्रः रोटिकाः चतुर्भ्यः शिशुभ्यः परिवेशयति. एवम् अभ्यासः कर्तव्यः. अन्यासु भाषासु संख्यापदानां लिङ्गं नास्ति, किन्तु संस्कृतं तु अन्या भाषावत् नास्ति. संस्कृतं दैवी वाक्, विशिष्टा भाषा संस्कृतम्. अतः अत्र विशिष्टांशाः भवन्ति. संख्यापदानामपि लिङ्गम् इति व्यवस्था अस्ति. अस्तु, इदानीं रूपालक्ष्मी भगिनी भवत्याः अवकाशः समाप्तः वा? आम्. इदानीं प्रतिभा भगिनी तत्र त्रयोदशं वाक्यं पठतु. अस्तु. द्वयोः वृक्षयोः औन्नत्यं पश्य. पुल्लिङ्गशब्दः षष्ठी विभक्ति. षष्ठी विभक्तिः. उत्तमं. द्विवचनं. द्वे बालिके विद्यालये सम्यक् पठतः. स्त्रीलिङ्गशब्दः द्वितीया विभक्ति द्विवचनं. द्वितीया विभक्तिः वा? प्रथमा विभक्ति द्विवचनम्. अन्तिमं वाक्यं पठतु. द्वौ बालकौ वेगेन धावतः. पुल्लिङ्गशब्दः प्रथमा विभक्तिः द्विवचनम्. सम्यक्. इदानीं तत्र ग्रन्थे 215 इकारान्तः नित्यं द्विवचनान्तः द्विशब्दः तस्य पुल्लिङ्गरूपाणि वदतु. द्वौ द्वौ द्वाभ्यां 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 द्वयोः द्वयोः. राधिका भगिनी स्त्रीलिङ्गरूपाणि. द्वे द्वे द्वाभ्यां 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 द्वयोः द्वयोः. रूपालक्ष्मी भगिनी नपुंसकलिङ्गरूपाणि. द्वे द्वे द्वाभ्यां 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 द्वयोः द्वयोः. एकैकं वाक्यं प्रतिभा भगिनी पुल्लिङ्गरूपम् उपयुज्य.
सः द्वाभ्यां हस्ताभ्यां कार्यं कृतवान्। उत्तमं। राधिका भगिनी। द्वाभ्यां सखीभ्याम् अहं मधुरं लड्डुकं यच्छामि। का विभक्तिः तत्र? चतुर्थी। चतुर्थी। उत्तमम्। इदानीं रूपालक्ष्मी भगिनी। द्वयोः I'm not getting anything. राधिका भगिनी वा प्रतिभा भगिनी वा नपुंसकलिङ्गरूपम् उपयुज्य? द्वयोः पुष्पयोः भक्ताः द्वयोः पुष्पयोः पूजां करोति। कः करोति? पूजां करोति। कः करोति? कः पूजां करोति? कः हू कः पूजां करोति? भक्ताः I told sir first. भक्ताः करोति। भक्ताः करोति। भक्तः कः पूजां करोति? भक्तः पूजां करोति। द्वयोः पुष्पयोः भक्तः पूजां करोति। तत्र द्वयोः पुष्पयोः का विभक्तिः चिन्तिता? षष्ठी। इदानीं वाक्यस्य कः अर्थः? ಒಬ್ಬ ಭಕ್ತನು ಎರಡು ಪುಷ್ಪಗಳಿಗೆ ಪೂಜಾ ಮಾಡಿದನು. two flowers इति अर्थः. सः एव इष्टः अर्थः वा? Did you desire to tell that sentence? That one devotee worshipped two flowers. No sir. Now what did you intend to convey? That one devotee with ಗೆ ಯಾವ ವಿಭಕ್ತಿ ಯೂಸ್ ಮಾಡಬೇಕು? ವಿತ್. ಸಾಧನಂ ಸಾಧನಾರ್ಥೆ ಕಾ ವಿಭಕ್ತಿಃ? तृतीया विभक्ति. तृतीया विभक्तिः. इदानीं वाक्यस्य परिष्कारं कृत्वा पुनः वाक्यं वदतु. तृतीया विभक्ति रूपं द्वाभ्यां पुष्पैः. कथं द्वाभ्यां पुष्पैः? द्वाभ्याम् इस् टु, पुष्पैः इस् बहुवचनम्. ಎರಡು ಕಡೆನೂ ದ್ವಿವಚನೆ ಇರಬೇಕಲ್ವಾ? द्वाभ्यां पुष्पाभ्यां. द्वाभ्यां पुष्पाभ्यां भक्ताः देवाः पूजां करोति. देवस्य पूजां करोति. भक्ताः करोति. पुनः समानः दोषः. भक्तः. यदि भक्ताः तर्हि किं भवति क्रियापदम्? भक्ताः करोति कुर्वन्ति. समानः दोषः न कर्तव्यः. Yes sir. भक्ताः करोति. देवस्य पूजां. द्वाभ्यां पुष्पाभ्यां भक्ताः देवस्य पूजां कुर्वन्ति. संस्कृतस्य कः प्रश्नः? करोति कुरुतः. If it is भक्तौ कुरुतः. करोति कुरुतः कुर्वन्ति. राधिका भगिनी कः प्रश्नः? द्वयोः मित्रयोः समीपे अहम् उपविष्टामि. सम्यक् महोदय.
मंदं मंदं क्रियापदं सम्यक् न श्रुतं द्वयोः मित्रयोः किम् अग्रे? समीपे समीपे अहं तिष्ठामि अथवा पूर्वं किम् उक्तवती? उपविशामि उपविशामि। सम्यक् अस्ति वाक्यं। द्वयोः समीपे मित्रयोः समीपे समीपे द्वयोः मित्रयोः समीपम् अथवा समीपे अहम् उपविशामि। उत्तमं वाक्यं। तत्र का विभक्तिः? षष्ठी वा सप्तमी वा? षष्ठी। षष्ठी। यदा समीपशब्दस्य प्रयोगः भवति षष्ठी विभक्तिः एव प्रयोक्तव्या। तर्हि अद्य अलम् एतावता अलम्। अलम् नाम किम्? साकु। साकु। एतावता अलम्। अलम् शब्दस्य प्रयोगे का विभक्तिः? तृतीया। एतावता चतुर्थी अपि भवति। यथा रावणाय रामः अलम्। सीतान्वेषणाय हनुमान् अलम्। कः अर्थः वाक्यस्य? He is enough to search Sita. रावणाय रामः अलम्। कः अर्थः? Rama alone is enough for Ravana. तत्र चतुर्थी विभक्तिः। Sir, once again, sir. Once again. पुनरेकवारं वदामि। रामः रावणाय अलम्। हनुमान् सीतान्वेषणाय अलम्। रामः रावणाय अलम्। ರಾವಣನಿಗೆ ರಾಮ ಸಾಕು. ಲಕ್ಷ್ಮಣ, ವಾನರಸೇನ ಇದೆಲ್ಲ ಬೇಕಾಗಿಲ್ಲ. ಅವ್ರಿಗೆ ಸುಮ್ಮನೆ ಒಂದು ಅವಕಾಶ ಕೊಡಕ್ಕೆ ಅವ್ರನ್ನೆಲ್ಲ ಸೇರಿಸ್ಕೊಂಡ ರಾಮ. ಬಟ್ ಟು ಡಿಫೀಟ್ ರಾವಣಸ್ಯ ವಧಾರ್ಥಂ, ರಾವಣಸ್ಯ ಮಾರಣಾರ್ಥಂ ರಾಮಃ ಏಕಃ पर्याप्तः इति अर्थे रामः रावणाय अलम् इति वाक्यप्रयोगः। Rama is enough for Ravana. तथैव हनुमान् सीतान्वेषणाय अलम्। भवन्तः वदन्तु वाक्यम् एवं चतुर्थी विभक्ति प्रयोगेण। मनोज महोदयाय संस्कृत छात्राणाय मनोज महोदयाय तत्र रावणाय चतुर्थी विभक्तिः उपयुक्ता। छात्रैः संस्कृत किं भवती किं वक्तुम् इच्छति? like you are enough like for us to teach anta atara. तर्हि संस्कृत छात्रेभ्यः संस्कृत छात्रेभ्यः फॉर संस्कृत स्टूडेंट्स मनोज महोदयः संस्कृत छात्रेभ्यः अलम्। ओके ओके इति वाक्यम्। अस्य विपरीतमपि सम्यक् अस्ति। मनोज महोदयाय संस्कृत छात्राः अलम्। अस्य वाक्यस्य कः अर्थः? like we are enough to trouble you. मम कृते संस्कृत छात्राः सन्ति चेत् मम जीवनं सफलम् इति अर्थः।
अन्यत् किमपि न आवश्यकम् अस्मिन् जगति, अस्मिन् लोके, अस्मिन् जीवने। संस्कृतछात्राः, उत्तमाः संस्कृतछात्राः सन्ति चेत् मनोज महोदयः सन्तुष्टः इति अर्थः तत्। सर दट् विपरीतवाक्य अर्थं न विपरीतम् उल्टा वाक्य। प्रथमं वाक्यं किं? संस्कृतछात्रेभ्यः मनोज महोदयः अलम् ಅಂದ್ರೆ ಸ್ಟೂಡೆಂಟ್ಸ್ಗೆ ಅವರೊಬ್ಬರಿದ್ರೆ ಸಾಕು, ಇನ್ಯಾರು ಬೇಡ ಹೇಳ್ಕೊಳಕ್ಕೆ. ವಿಪರೀತಂ ವಾಕ್ಯಂ ಟೀಚರ್ಗೆ 4 ಜನ ಸರಿಯಾಗಿ ಕಲ್ತ್ಕೊಳ್ಳೋರಿದ್ರೆ ಸಾಕು, ಇನ್ಯಾರು ಬೇಕಾಗಿಲ್ಲ ಟೀಚರ್ಗೆ, ಇನ್ನೇನು ಬೇಕಾಗಿಲ್ಲ ಜೀವನದಲ್ಲಿ. ಅವಗತಂ ವಾ? ಅವಗತಂ. ನೀವು ಬರೀ ಕ್ಲಾಸ್ ಅಲ್ಲಿ ನಂದು ಅದ್ಯ ಮಮ ಅಭಿಯೋಗಃ ಅಸ್ತಿ. ಅಭಿಯೋಗಃ ನಾಮ ಕಂಪ್ಲೇಂಟ್. ನನ್ನ ಕಂಪ್ಲೇಂಟ್ ಏನಂದ್ರೆ ಪಾಠ ಸಮಯದಲ್ಲಿ ಮಾತ್ರ ಸಂಸ್ಕೃತ ಗ್ರಂಥ ಓಪನ್ ಮಾಡ್ತಾ ಇದ್ದೀರಾ. ಈಗ ಕ್ಲಾಸಿಗೆ ಬಂದಾಗ ಫಸ್ಟ್ ಕ್ಲಾಸ್ಗೂ 20th ಪಾಠ, ಇವತ್ತು 20th ಕ್ಲಾಸು. ನಿಮ್ ಪ್ರೊನೌನ್ಸಿಯೇಷನ್ ಅಲ್ಲಿ, ವಿಭಕ್ತಿ ಗ್ರಹಣದಲ್ಲಿ ಇಂಪ್ರೂವ್ಮೆಂಟ್ ಕಾಣಿಸ್ತಾ ಇಲ್ಲ ನಮ್ಗೆ. ನನ್ನ ಕಂಪ್ಲೇಂಟ್ ಅದು. ನೀವು ಬರೀ ವಾರಕ್ಕೊಂದ್ಸರಿ ನಾನ್ ಪಾಠ ಮಾಡಿದಾಗ ಮಾತ್ರ ಪುಸ್ತಕ ತೆಗೆದು ಓದದ್ದು ಆತರ ಮಾಡಿದ್ರೆ ಅಸಂತುಷ್ಟ, ನನಗೆ ಅಸಂತೋಷ. ನನಗ್ ಗೊತ್ತಾಗುತ್ತೆ ಕ್ಲಾಸ್ ಅಲ್ಲಿ ವಾಕ್ಯಗಳು ಹೇಳಿದಾಗ ಯಾರು ಅಭ್ಯಾಸ ಮಾಡಿ ಬರ್ತಾ ಇದಾರೆ, ಯಾರು ಅಭ್ಯಾಸ ಮಾಡದೆ ಬರ್ತಾ ಇದಾರೆ ಅಂತ ನನಗೆ ಸ್ಪಷ್ಟವಾಗಿ ತಿಳಿಯುತ್ತೆ. ಅತಃ ಮಾಡ್ಬೇಕು. ಮಿಕ್ಕಿದ ಟೈಮ್ ಅಲ್ಲಿನೂ ನೀವು ನಿರ್ಣಯ ಮಾಡ್ಕೋಬೇಕು, ಇಷ್ಟು ಟೈಮ್ ಆದ್ರೂ ನಾನು ಕೊಡ್ತೀನಿ ಅಂತ. ಏನಕ್ಕೆ ಕೊಡ್ತೀನಿ? ನನ್ನ ಇವಾಗ ಸಂಸ್ಕೃತ ನನಗೆ ಇಷ್ಟ ಅಂತ ಮಾತ್ರ ಉದ್ದೇಶ ಇಟ್ಕೊಂಡು ನೀವು ಕಲಿಬಾರ್ದು. ನಾವ್ಯಾರು ಇಲ್ಲ ಅಂದ್ರೆ ಸಂಸ್ಕೃತ ಭಾಷಾಯಾಹ ಶಿಕ್ಷಣಾರ್ಥಂ ಯದಿ ವಯಂ ನ ಸ್ಮಃ ತರ್ಹಿ ಸಂಸ್ಕೃತಮೇವ ಮರಣಂ ಪ್ರಾಪ್ನೋತಿ ಇತಿ ಸ್ಥಿತಿಃ ದುಸ್ಥಿತಿಃ ಅಸ್ಮಾಕಂ ಲೋಕೆ. ಯದಿ ವಯಂ ಕೇಚನ ಜನಾಃ 4 ಜನಾಃ ಸಂಸ್ಕೃತಸ್ಯ ಅಧ್ಯಯನಂ ನ ಕುರ್ಮಃ ತರ್ಹಿ 10 ವರ್ಷೈಃ ಸಂಸ್ಕೃತಂ ಮರಣಂ ಪ್ರಾಪ್ಸ್ಯತಿ. ಅಸ್ಮಾಕಂ ಸಂಸ್ಕೃತಸ್ಯ ಪ್ರಾಣಾಃ ಅಸ್ಮಾಕಂ ಹಸ್ತೆ ಸಂತಿ. So we have to remember Sanskrit is the bridge for our future generation to our culture. Learning Sanskrit is not a hobby. Learning Sanskrit is our nitya karma, our sanatana dharma. ನೀವು ಎಷ್ಟು ಶ್ರದ್ಧೆಯಿಂದ ಊಟ ಮಾಡ್ತಿರೋ, ಪೂಜೆ ಮಾಡ್ತಿರೋ, ನ್ಯಾಷನಲ್ ಆಂಥಮ್ when it is sung you all stand up out of respect. ಅಷ್ಟೇ ಶ್ರದ್ಧೆಯಿಂದ, ಅಷ್ಟೇ ಧರ್ಮ ಬುದ್ಧಿಯಿಂದ, ಅಷ್ಟೇ ಕರ್ತವ್ಯತ, ಅಷ್ಟೇ ನಿಷ್ಠೆಯಿಂದ ಸಂಸ್ಕೃತಸ್ಯ ಅಧ್ಯಯನಂ ಕರ್ತವ್ಯ. ಸಂಸ್ಕೃತಂ ಅತಿಶೀಘ್ರಂ ಮರಿಷ್ಯತಿ. ನೀವು ಅದು ನೆನ್ಪಿಟ್ಕೋಬೇಕು ದಯವಿಟ್ಟು. ನನ್ಗೆ ಓಲ್ಡ್ ಏಜು ಏನೋ ಟೈಮ್ ಪಾಸ್ ಸಂಸ್ಕೃತ್ ಕಲಿತೀನಿ ಅಂತ ಉದ್ದೇಶ ಅಲ್ಲ ಇದು. ಸಂಸ್ಕೃತಸ್ಯ ಜೀವನಾರ್ಥಂ, ಸಂಸ್ಕೃತಸ್ಯ ರಕ್ಷಣಾರ್ಥಂ, ಸಂಸ್ಕೃತಸ್ಯ ಪೋಷಣಾರ್ಥಂ, ಸಂಸ್ಕೃತಸ್ಯ ಸೇವಾರ್ಥಂ येन भावेन सैनिकाः अस्माकं देशस्य सीमा रक्षणं कुर्वन्ति तेनैव भावेन वयं संस्कृतस्य पठनं कुर्मः. ते देशस्य रक्षणं कुर्वन्ति, वयं भारत संस्कृतेः रक्षणं कुर्मः. अवगतं वा? सैनिकाः देशस्य रक्षणं कुर्वन्ति, वयं संस्कृतज्ञाः भारतीय संस्कृतेः रक्षणं, संस्कृतिः कल्चर ट्रेडिशन परंपरा संप्रदाय वेदस्य रक्षणं, स्तोत्राणां रक्षणं, इतिहास पुराणानां रक्षणं, सर्वेषाम् एतेषां रक्षणं संस्कृतस्य अध्ययनेन एव भवति. अतः तत्र निष्ठा भवतु, श्रद्धा भवतु. अस्तु, अद्य पाठस्य समाप्तिं कुर्मः. तत्र दृढसङ्कल्पं कुर्वन्तु. अस्तु, पुनः श्वः अस्माकं पाठः न भवति. श्वः परीक्षा अस्ति. तत्र अहम् एकं नियमं लिखितवान्. ये छात्राः 60% बिलो 60% इत्यस्मात् न्यूनान् अंकान् प्राप्स्यन्ति ते मम कक्ष्यायां पुनः प्रवेष्टुम् अनर्हाः भविष्यन्ति. मिनिमम पासिंग मार्क 60. 60 ಸುಲಭದ್ದೇ ಕೊಡಿ. ಏನು
ಸುಲಭ ಕೊಡಿ ಅಂತ. तद् न शक्यते. यथा अहं श्रमं दधामि इत्युक्ते श्रमं करोमि तथैव अहं सम्यक् पाठनं न करोमि वा? भवतः न्यूनं न प्राप्नुवन्ति महोदय। नैव तथा न। अधिकमेव अङ्कान् प्राप्नुवन्ति यतः भवान् एव अध्यापकः, अतः अवश्यं निश्चयेन उत्तम अङ्कान् प्राप्नुवन्ति। तत्र केचन प्रश्नाः कठिनाः भवन्ति, केचन प्रश्नाः सरलाः भवन्ति। अहं न पीडयामि, अहं दुष्टः शिक्षकः नास्मि। अहं प्रोत्साहनं कर्तुमेव इच्छामि। प्रोत्साहनं कर्तुम् एव मम अपि इच्छा अस्ति। किन्तु केचन पाठार्थं न आगच्छन्ति, परीक्षां सम्यक् न लिखन्ति, अभ्यासान् सम्यक् न समापयन्ति। तेषां प्रति मम किम् असन्तोषः अस्ति, तेषु छात्रेषु मम असन्तोषः अस्ति। अतः तान् छात्रान् अहं स्मृत्वा तादृशं नियमं, कठिनं नियमम् अहं निश्चितवान्। अत्र भवत्यः छात्राः याः आगतवत्यः पाठार्थं, भवत्यः सर्वाः अपि उत्तमाः छात्राः। मम तत्र क्लेशः नास्ति, श्रद्धा अस्ति, भवतीनां श्रद्धा अस्ति। मम दुःखं कुत्र अस्ति इत्युक्ते अन्ये छात्राः ये नियततया श्रद्धया पाठार्थं न आगच्छन्ति, सन्देशं न प्रेषयन्ति, अभ्यासान् न समापयन्ति, तत्रैव मम कदाचित् दुःखं भवति। नाहं किं निष्कामी, अहं निष्कामी नास्मि। भगवान् कृष्णः तु निष्कामी, तस्य कामः न भवति, इच्छा न भवति। किन्तु अहं मानवः, यथा अहं श्रमं करोमि तथा अहं फलं प्राप्तुम् इच्छामि, अतः अहं निष्कामी नास्मि। अस्तु, अनेन अलम् श्वः प्रातः एव अहं किं परीक्षापत्रं प्रेषयिष्यामि। मम उद्देश्यमपि तदेव, अग्रे भवत्यः अध्यापिकाः भवन्तु इति। My goal is not to make you good students, my goal is to make you good teachers for future generation. Then only we can increase the number of people whom we can inspire and educate in Sanskritam. Okay, that is my humble prarthana. Then I request you to provide 2 days extra time, sir. We will definitely will not keep. You are allowed to take extra time. You have already informed me for completing the exam paper. By Tuesday you submit. Others will submit by Sunday. Some people have informed me. Those who informed, yes. Without informing, then default rule. Yes. Thank you. चिंता नास्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।